श्रीगुरुभ्यो नमः। हरिः ओं। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं कल्याणशैलनिलयायै नमः। ओं श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 4 अध्यायं 12 जयन्तीயின் சேவை. ओं नमश्चण्डिकायै व्यासोवाच तं दृष्ट्वा तु वरवतं घोरं शुक्रोत भगवान् भृगुः वेपमानोति दुःखार्तः प्रोवाच मधुसूदनं भृगुरुवाच अकृत्यं ते कृतं विष्णु जानन् पापं महामते वदोऽयं विप्रजाताय मनसा कर्तुमक्षमः आख्यातस्त्वं सत्त्वगुणाः स्मृतो ब्रह्मा च राजसः तदासौ तामसः शम्भुः विपरीतं कथं स्मृतं तामसस्त्वं कथं जातः कृतं कर्माति निन्दितम् अवत्या स्त्री त्वया विष्णु हता कस्मान्निरागसा। शपामि त्वां दुराचारं किमन्यत् प्रकरोमि ते विदुरोऽहं कृतः पाप त्वयाहं शक्रकारणात् न शपेऽहं तथा शक्रं शपे त्वां मधुसूदन सदाचलपरोऽसि त्वं कीटयोनिदुराशयः ये च त्वां सात्विकं प्राहुस्ते मूर्खा मुनयः किल तामसस्त्वं दुराचारः प्रत्यक्षं मे जनार्दन अवतारा मृत्युलोके सन्तु मच्चापसम्भवाः प्रायो गर्भभव दुःखं पुंक्ष्व पापाज्जनार्दन। व्यासोवाच ततस्तेनाथ शापेन नष्टे धर्मे पुनः पुनः लोकस्य च हितार्थाय जायते मनुष्येष्विह। राजोवाच भृगुभार्याः व्यासोवाच इति शप्त्वा हरिं रोषात् ददाधाय शिरस्त्वरं काये संयोज्य तरसा भृगुप्रोवाच कार्यवित् अत्यत्वां विष्णुना देवी हतां सञ्जीवयाम्यहं यदि कृष्णो मया धर्मो ज्ञायते चरितोऽपि वा तेन सत्येन जीवेत यदि सत्यं ब्रवीम्यहं पश्यन्तु देवता सर्वा मम तेजो बलं महत् अतिपस्त्वां प्रेक्ष्य शीताभिः जीवयामि तपोबलात् सत्यं शौचं तथा वेद यदि मे तपसो फलं। व्यासोवाच अद्भिसम्प्रोक्षिता देवी सत्यसञ्जीविता तथा उत्थिता परमप्रीता भृगोर्भार्या शुचिस्मिता ततस्तां सर्वभूतानि एवं सञ्जीविता तेन भृगुणा वरवर्णिनि विस्मयं परमं जग्मुः देवासेन्द्राविलोक्य तत् इन्द्रसुरानतोवाच मुनिना जीविता सती काव्यतप्त्वा तपो घोरं किं करिष्यति मन्त्रवित्। व्यासोवाच गदा निद्रा सुरेन्द्रस्य देहे क्षेममभून्नृप स्मृत्वा काव्यस्य वृत्तान्तं मन्त्रार्थमतिदारुणं विमृश्य मनसा शक्रो जयन्तीं स्वसुतां तदा उवाच कन्यां सार्वङ्गीं स्मितपूर्वं मितं वचः गच्छ पुत्री मया दत्ता काव्याय त्वं तपस्विने समाराधय तन्वङ्गीं मत्कृते तं वशं कुरु उपचारै मुनिं तस्थैः। सा पितुर्वचनं श्रुत्वा तत्रागच्छन् मनोरमा तमपश्यद् विशालाक्षी पिबन्धं धूममाश्रमे तस्य देहं समालोक्य स्मृत्वा वाक्यं विदुस्तथा कदलीदलमादाय बीजयामास तं मुनिं निर्मलं शीतलं वारी समानीय सुवासितं पानाय कल्पयामास भक्त्या परमया लघु छायां त्रातभद्रेण भास्करे मध्यगे सती रचयामास तन्वङ्गी स्वयं धर्मे स्थिता सती फलान्यानीय दिव्यानि पक्वानि मधुराणि च मुमुचाग्रे मुनेस्तस्य भक्षार्थं विहितानि च कुशाप्रादेशमात्रा हि हरिता शुकसन्निभाः तदाग्राग्रेत पुष्पाणि निद्रार्थं कल्पयामास संस्तरं पल्लवान्वितं तस्मिन् मुनौ चादरस्था चकार व्यजनं शनैः हावभावादिकं किञ्चिद् विकारजननं च तत् न चकार जयन्ती सा शापपीता मुनेस्तदा स्तुतिं चकार तन्वङ्गी गीर्भिस्तस्य महात्मनः सुभाषिण्यनुकूलाभिः
प्रीतिकर्तृभिरभ्युत प्रबुद्धे जलमादाय दताराचमनाय च मनोनुकूलं सततं कुर्वन्ति व्यचरत्तदा इन्द्रोऽपि सेवकांस्तत्र प्रेषयामास चातुरः प्रवृत्तिं ज्ञातु कामो वै मुनेस्तस्य जितात्मनः एवं बहूनि वर्षाणि परिचर्या पराभवत् पूर्णे वर्षसहस्रे तु परितुष्टो महेश्वरः वरेण चिन्तयामास काव्यं प्रीतमनाहरः ईश्वरोवाच यच्च किञ्चिदपि ब्रह्मन् विद्यते भृगुनन्दन प्रतिपश्यसि यत्सर्वं यच्च वाच्यं न कस्यचित् सर्वाभिभावगत्वेन भविष्यसि न संशयः अवद्य सर्वभूतानां प्रजेशश्च द्विजोत्तमः व्यासोवाच एवं दत्त्वा वरां चं भूः तत्रैवान्तरदेयत काव्यस्तामत संवीक्ष्य जयन्तीं वाक्यमब्रवीत् कासि कस्यासि शुश्रोणि ब्रूहि किं ते चिकीर्षितं किमर्थमिह सम्प्राप्ता कार्यं वद वरोर्मे किं वाञ्छसि करोमि ततः सा तु मुनिं प्राह जयन्ती मुदितानना चिकीर्षितं मे भगवंस्तपसा ज्ञातुमर्हसि शुक्र उवाच ज्ञातं मया तथापि त्वं ब्रूहि यन्मनसेप्सितं करोमि सर्वथा भद्रं प्रीतोऽस्मि परिचर्यया जयन्ती उवाच शक्रस्याहं सुधा ब्रह्मन् पित्रा तुभ्यं समर्पिता जयन्ती नाम तश्चाहं जयन्ता वरजामुने सखामास्मि त्वयि विभो वाञ्छितं कुरु मे दुनारं स्ये त्वया महाभागधर्मतः प्रीतिपूर्वकं शुक्र उवाच मया सह त्वं शुश्रोणि 10 वर्षाणि भामिनि सर्वैः भूतैरदृश्या च रमस्वेह यदृच्छया व्यासोवाच एवमुक्त्वा गृहं गत्वा जयन्त्या पाणिमुद्वहन् तया सह वसद्देव्या 10 वर्षाणि भार्गवः अदृश्य सर्वभूतानां मायया संवृतप्रभः दयिता तमागतं धृत्वा कृतार्थं मन्त्रसंयुतम् अभिजग्मुर्गृहे तस्य मुदितास्ते दिदृक्षवः नापश्यन् रममाणं ते जयन्त्या सह संयुतं तदा विमनसत्सर्वे जाता भग्नोद्यमाश्च ते चिंता पराति दीनाच वीक्षमाणा पुनः पुनः अदृष्ट्वा तं तु संवृद्धं प्रतिजग्मुर्यथा गतं स्वगृहान् दैत्यवर्यास्ते चिन्ताविष्टाभयातुराः रममाणं तथा ज्ञात्वा शक्र प्रोवाच तं गुरुम् गच्छाद्यदानवान् ब्रह्मन्मायया त्वं प्रलोभय अस्माकं कुरु कार्यं त्वं बुद्ध्या सञ्चिन्त्य मानद तच्छ्रुत्वा वचनं काव्यं रममाणं सुसंवृतं ज्ञात्वा तद्रूपमास्ताय दैत्यान् प्रत्यययौ गुरुः गत्तु तत्रापि भक्त्या सौ दानवान् समुपाह्वयत् आगतास्ते सुरा सर्वे तदृशु काव्यमग्रतः प्रणम्य संस्थिता सर्वे काव्यं मत्वातिमोहिताः न विदुस्ते गुरोर्मायां काव्यरूपविभाविनीं तानुवाच गुरुकाव्यरूपप्रच्छन्नमायया स्वागतं मम या ज्ञानं प्राप्तोऽहं वोहिताय वै अहं वो बोधयिष्यामि तच्छ्रुत्वा प्रीतमनसो जातास्ते दानवोत्तमः कृतकार्यं गुरुं मध्वा जघृषुस्ते विमोहिताः प्रणेमुस्ते मुदा युक्ता निरातङ्गा गतौ व्यताः देवेभ्यश्च भयं त्यक्त्वा तस्तु सर्वे निरामयाः इति श्रीमद्देवी भागवतमहापुराणे 18सहस्र्यां संहितायां 4थस्कन्धे जयन्त्या शुक्रः सहवासवर्णनं नाम 12 ॐ श्रीजगदम्बार्पणमस्तु।